अथर्ववेदस्य प्रथमकाण्डस्य तृतीयसूक्तम्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ विद्मा शरस्य पितरं पर्जन्यं शतवृष्ण्यं तेना आते तन्वे शङ्कारं पृथिव्यान्ते निषेचनं बहिष्टे अस्तु बालिते विद्मा शरस्य पितरं मित्रं शतवृष्ण्यं तेना आते तन्वे शङ्कारं पृथिव्यान्ते निषेचनं बहिष्टे अस्तु बालिते विद्मा शरस्य पितरं वरुणं शतवृष्ण्यं तेना आते तन्वे शङ्कारं पृथिव्यान्ते निषेचनं बहिष्टे अस्तु बालिते विद्मा शरस्य पितरं चन्द्रं शतवृष्ण्यं तेना आते तन्वे शङ्कारं पृथिव्यान्ते निषेचनं बहिष्टे अस्तु बालिते विद्मा शरस्य पितरं सूर्यं शतवृष्ण्यं तेना आते तन्वे शङ्कारं पृथिव्यान्ते निषेचनं बहिष्टे अस्तु बालिते यदान्त्रेषु गवीन्योर्यद्वस्तावधि संश्रुतम् एवाते मूत्रम् मुच्यतां बहिर्बालिते सर्वकम् प्रत्येभिनद्धमेहानं वर्त्रं वेशन्त्या एवाते मूत्रं मुच्यतां बहिर्बालिते सर्वकम् विषेतन्ते वस्तिबिलं समुद्रस्य दधेरिव एवाते मूत्रं मुच्यतां बहिर्बालिते सर्वकम् यथे शुका परापतदव सृष्टादिधन्वानः एवाते मूत्रं मुच्यतां बहिर्बालिते सर्वकम् ॐ शान्तिः शान्तिः शान्तिः।